स्तोत्रमहामन्त्रस्य अगस्त्यो भगवान् ऋषिः अनुष्टुप् छन्दः आदित्यो देवता शृङ्वीजं णिं शक्तिः शुङ्कीलकं मम आदित्यप्रसादसिद्ध्यर्थे जपे विनियोगः ध्यानं जपाकुसुमसङ्कासं द्विभुजं पद्महस्तकं सिन्दूराम्बरमाल्यं च रक्तगन्धानुलेपनम् माणिक्यरत्नखचितसर्वाभरणभूषितं सप्तास्वरथवाहं तु मेरुं चैव प्रदक्षिणम् देवासुरवरैर्वन्द्यं घृणीभिः परिसेवितं ध्यायेत् पठेत् सगुणार्घं सूर्यस्य कवचमुदा घृणिः पातु शिरोदेशे सूर्यः पातु ललाटकम् आदित्यो लोचने पातु श्रुति पातु दिवाकरः घ्राणं पातु सदा भानुः मुखं पातु सदा रविः जीवं पातु जगन्नेत्रः कण्ठं पातु विभावशुः स्कन्धो ग्रहपतिः पातु भुजौ पातु प्रभाकरः करावजकरः पातु हृदयं पातु नभो मणिः द्वादशात्मकटिं पातु सविता पातु शक्तिनी उरु पातु सूरसृष्टो जानुनी पातु भास्करः जङ्घे मे पातु मार्ताण्डो गुल्फे पातु द्विसाङ्गपतिः पादौ दिनमणिः पातु मित्रोऽखिलं वपुः आदित्यकवचं पुण्यं वेद्यं वज्रसन्निभं सर्वरोगभयादिभ्यो म्युच्यते नात्र संशयः संवत्सरमुपासित्वा साम्राज्यपदवीं लभेत् अशेषरोगशान्त्यर्थं ध्यायेदादित्यमण्डलम् अनेकरत्नसंयुक्तं स्वर्णमाणिक्यभूषणं कल्पवृक्षसमाकीर्णं कदम्बकुसुमप्रियं सिन्दूरवर्णाय सुमण्डलाय सुवर्णरत्नाभरणाय तुभ्यं पद्मादिनेत्रे च सुपङ्कजाय ब्रह्मेन्द्रनारायणशङ्कराय शरक्तचूर्णं ससुवर्णतोयं सकुङ्कुमाभं सकुशं सपुष्पं प्रदत्तमादाय च हेमपात्रे प्रशस्तनादं भगवन् प्रसीद। ॐ अस्य श्री आदित्यकवचस्तोत्रमहामन्त्रस्य अगस्त्यो भगवान् ऋषिः अनुष्टुप् छन्दः आदित्यो देवता शृङ्वीजं णिं शक्तिः शुङ्कीलकं मम आदित्यप्रसादसिद्ध्यर्थे जपे विनियोगः ध्यानं जपाकुसुमसङ्कासं द्विभुजं पद्महस्तकं सिन्दूराम्बरमाल्यं च रक्तगन्धानुलेपनम् माणिक्यरत्नखचितसर्वाभरणभूषितं सप्तास्वरथवाहं तु मेरुं चैव प्रदक्षिणम् देवासुरवरैर्वन्द्यं घृणीभिः परिसेवितं ध्यायेत् पठेत् सगुणार्घं सूर्यस्य कवचमुदा घृणिः पातु शिरोदेशे सूर्यः पातु ललाटकम् आदित्यो लोचने पातु श्रुति पातु दिवाकरः घ्राणं पातु सदा भानुः मुखं पातु सदा रविः
जीवां पातु जगन्नेत्रः कण्ठं पातु विभावशुः स्कन्धो ग्रहपतिः पातु भुजौ पातु प्रभाकरः करावजकरः पातु हृदयं पातु नभो मणिः द्वादशात्मकटिं पातु सविता पातु शक्तिनी उरु पातु सूरसृष्टो जानुनी पातु भास्करः जङ्घे मे पातु मार्ताण्डो गुल्फे पातु द्विसाङ्गपतिः पादौ दिनमणिः पातु मित्रोऽखिलं वपुः आदित्यकवचं पुण्यं वेद्यं वज्रसन्निभं सर्वरोगभयादिभ्यो म्युच्यते नात्र संशयः संवत्सरमुपासित्वा साम्राज्यपदवीं लभेत् अशेषरोगशान्त्यर्थं ध्यायेदादित्यमण्डलम् अनेकरत्नसंयुक्तं स्वर्णमाणिक्यभूषणं कल्पवृक्षसमाकीर्णं कदम्बकुसुमप्रियं सिन्दूरवर्णाय सुमण्डलाय सुवर्णरत्नाभरणाय तुभ्यं पद्मादिनेत्रे च सुपङ्कजाय ब्रह्मेन्द्रनारायणशङ्कराय शरक्तचूर्णं सुवर्णतोयं कुङ्कुमाभं सकुशं सपुष्पं प्रदत्तमादाय च हेमपात्रे प्रशस्तनादं भगवन् प्रसीद। ॐ अस्य श्री आदित्यकवचस्तोत्रमहामन्त्रस्य अगस्त्यो भगवान् ऋषिः अनुष्टुप् छन्दः आदित्यो देवता श्रीं णिं शक्तिः शुङ्कीलकं ममादित्यप्रसादसिद्ध्यर्थे जपे विनियोगः ध्यानं जपाकुसुमसङ्कासं द्विभुजं पद्महस्तकं सिन्दूराम्बरमाल्यं च रक्तगन्धानुलेपनं माणिक्यरत्नखचितसर्वाभरणभूषितं सप्तास्वरथवाहं तु मेरुं चैव प्रदक्षिणम् देवासुरवरैर्वन्द्यं घृणीभिः परिसेवितं ध्यायेत् पठेत् सगुणार्भं सूर्यस्य कवचमुदा घृणिः पातु शिरोदेशे सूर्यः पातु ललाटकम् आदित्यो लोचने पातु श्रुति पातु दिवाकरः घ्राणं पातु सदा भानुः मुखं पातु सदा रविः जीवां पातु जगन्नेत्रः कण्ठं पातु विभावशुः स्कन्धो ग्रहपतिः पातु भुजौ पातु प्रभाकरः करावजकरः पातु हृदयं पातु नभो मणिः द्वादशात्मकटिं पातु सविता पातु शक्तिनी उरु पातु सूरसृष्टो जानुनी पातु भास्करः जङ्घे मे पातु मार्ताण्डो गुल्फे पातु द्विसाङ्गपतिः पादौ दिनमणिः पातु मित्रोऽखिलं वपुः आदित्यकवचं पुण्यं वेद्यं वज्रसन्निभं सर्वरोगभयादिभ्यो म्युच्यते नात्र संशयः संवत्सरमुपासित्वा साम्राज्यपदवीं लभेत् अशेषरोगशान्त्यर्थं ध्यायेदादित्यमण्डलम् अनेकरत्नसंयुक्तं स्वर्णमाणिक्यभूषणं कल्पवृक्षसमाकीर्णं कदम्बकुसुमप्रियं सिन्दूरवर्णाय सुमण्डलाय सुवर्णरत्नाभरणाय तुभ्यं पद्मादिनेत्रे च सुपङ्कजाय ब्रह्मेन्द्रनारायणशङ्कराय
शरक्तचूर्णं स सुवर्णतोयं सा कुङ्कुमाभं स कुशं स पुष्पं प्रदत्तमादाय च हेमपात्रे प्रशस्तनादं भगवन् प्रसीद। ॐ अस्य श्री आदित्यकवचस्तोत्र महामन्त्रस्य अगस्त्यो भगवान् ऋषिः अनुष्टुप् छन्दः आदित्यो देवता शृङ्बीजं णिं शक्तिः शुङ्कीलकं मम आदित्यप्रसादसिद्ध्यर्थे जपे विनियोगः। ध्यानं जपाकुसुमसङ्कासं द्विभुजं पद्महस्तकं सिन्दूराम्बरमाल्यं च रक्तगन्धानुलेपनम् माणिक्यरत्नखचितसर्वाभरणभूषितम् सप्तास्वरथवाहं तु मेरुं चैव प्रदक्षिणम् देवासुरवरैर्वन्द्यं घृणीभिः परिसेवितं ध्यायेत् पठेत् सगुणार्भं सूर्यस्य कवचमुदा घृणिः पातु शिरोदेशे सूर्यः पातु ललाटकम् आदित्यो लोचने पातु श्रुति पातु दिवाकरः घ्राणं पातु सदा भानुः मुखं पातु सदा रविः जीवं पातु जगन्नेत्रः कण्ठं पातु विभावशुः स्कन्धो ग्रहपतिः पातु भुजौ पातु प्रभाकरः करावजकरः पातु हृदयं पातु नभो मणिः द्वादशात्मकटिं पातु सविता पातु शक्तिनी उरु पातु सूरसृष्टो जानुनी पातु भास्करः जङ्घे मे पातु मार्ताण्डो गुल्फे पातु द्विसाङ्गपतिः पादौ दिनमणिः पातु पातु मित्रोऽखिलं वपुः आदित्यकवचं पुण्यं वेद्यं वज्रसन्निभं सर्वरोगभयादिभ्यो म्युच्यते नात्र संशयः संवत्सरमुपासित्वा साम्राज्यपदवीं लभेत् अशेषरोगशान्त्यर्थं ध्यायेदादित्यमण्डलम् अनेकरत्नसंयुक्तं स्वर्णमाणिक्यभूषणं कल्पवृक्षसमाकीर्णं कदम्बकुसुमप्रियं सिन्दूरवर्णाय सुमण्डलाय सुवर्णरत्नाभरणाय तुभ्यं पद्मादिनेत्रे च सुपङ्कजाय ब्रह्मेन्द्रनारायणशङ्कराय शरक्तचूर्णं स सुवर्णतोयं सा कुङ्कुमाभं स कुशं स पुष्पं प्रदत्तमादाय च हेमपात्रे प्रशस्तनादं भगवन् प्रसीद। ॐ अस्य श्री आदित्यकवचस्तोत्र महामन्त्रस्य अगस्त्यो भगवान् ऋषिः अनुष्टुप् छन्दः आदित्यो देवता शृङ्बीजं णिं शक्तिः शुङ्कीलकं मम आदित्यप्रसादसिद्ध्यर्थे जपे विनियोगः। ध्यानं जपाकुसुमसङ्कासं द्विभुजं पद्महस्तकं सिन्दूराम्बरमाल्यं च रक्तगन्धानुलेपनम् माणिक्यरत्नखचितसर्वाभरणभूषितं सप्तास्वरथवाहं तु मेरुं चैव प्रदक्षिणम् देवासुरवरैर्वन्द्यं घृणीभिः परिसेवितं ध्यायेत् पठेत् सगुणार्भं
सूर्यस्य कवचमुदा गृणिः पातु शिरोदेशे सूर्यः पातु ललाटकम् आदित्यो लोचने पातु श्रुति पातु दिवाकरः घ्राणं पातु सदा भानुः मुखं पातु सदा रविः जीवं पातु जगन्नेत्रः कंठं पातु विभावशुः स्कन्धो ग्रहपतिः पातु भुजौ पातु प्रभाकरः करावजकरः पातु हृदयं पातु नभो मणिः द्वादशात्मा कटिं पातु सविता पातु शक्तिनी उरु पातु सूरसृष्टो जानुनी पातु भास्करः जङ्घे मे पातु मार्ताण्डो गुल्फे पातु द्विसाङ्गपतिः पादौ दिनमणिः पातु पातु मित्रोऽखिलं वपुः आदित्यकवचं पुण्यं वेद्यं वज्रसन्निभं सर्वरोगभयादिभ्यो म्युच्यते नात्र संशयः संवत्सरमुपासित्वा साम्राज्यपदवीं लभेत् अशेषरोगशान्त्यर्थं ध्यायेदादित्यमण्डलम् अनेकरत्नसंयुक्तं स्वर्णमाणिक्यभूषणं कल्पवृक्षसमाकीर्णं कदम्बकुसुमप्रियं सिन्दूरवर्णाय सुमण्डलाय सुवर्णरत्नाभरणाय तुभ्यं पद्मादिनेत्रे च सुपङ्कजाय ब्रह्मेन्द्रनारायणशङ्कराय शरक्तचूर्णं स सुवर्णतोयं स कुङ्कुमाभं सकुशं सपुष्पं प्रदत्तमादाय च हेमपात्रे प्रशस्तनादं भगवन् प्रसीद। ॐ अस्य श्री आदित्यकवचस्तोत्रमहामन्त्रस्य अगस्त्यो भगवान् ऋषिः अनुष्टुप् छन्दः आदित्यो देवता शृङ्गबीजं णिं शक्तिः शुङ्कीलकं मम आदित्यप्रसादसिद्ध्यर्थे जपे विनियोगः ध्यानं जपाकुसुमसङ्कासं द्विभुजं पद्महस्तकं सिन्दूराम्बरमाल्यं च रक्तगन्धानुलेपनम् माणिक्यरत्नखचितसर्वाभरणभूषितं सप्तास्वरथवाहं तु मेरुं चैव प्रदक्षिणम् देवासुरवरैर्वन्द्यं घृणीभिः परिसेवितं ध्यायेत् पठेत् सगुणार्भं सूर्यस्य कवचमुदा गृणिः पातु शिरोदेशे सूर्यः पातु ललाटकम् आदित्यो लोचने पातु श्रुति पातु दिवाकरः घ्राणं पातु सदा भानुः मुखं पातु सदा रविः जीवं पातु जगन्नेत्रः कंठं पातु विभावशुः स्कन्धो ग्रहपतिः पातु भुजौ पातु प्रभाकरः करावजकरः पातु हृदयं पातु नभो मणिः द्वादशात्मा कटिं पातु सविता पातु शक्तिनी उरु पातु सूरसृष्टो जानुनी पातु भास्करः जङ्घे मे पातु मार्ताण्डो गुल्फे पातु द्विसाङ्गपतिः पादौ दिनमणिः पातु पातु मित्रोऽखिलं वपुः आदित्यकवचं पुण्यं वेद्यं वज्रसन्निभं सर्वरोगभयादिभ्यो म्युच्यते नात्र संशयः संवत्सरमुपासित्वा साम्राज्यपदवीं लभेत् अशेषरोगशान्त्यर्थं ध्यायेदादित्यमण्डलम्
अनेकरत्नसंयुक्तं स्वर्णमाणिक्यभूषणं कल्पवृक्षसमाकीर्णं कदम्बकुसुमप्रियं सिन्दूरवर्णाय सुमण्डलाय सुवर्णरत्नाभरणाय तुभ्यं पद्मादिनेत्रे च सुपङ्कजाय ब्रह्मेन्द्रनारायणशङ्कराय शरक्तचूर्णं ससुवर्णतोयं सा कुङ्कुमाभं सकुशं सपुष्पं प्रदत्तमादाय च हेमपात्रे प्रशस्तनादं भगवन् प्रसीद। ॐ अस्य श्री आदित्यकवचस्तोत्र महामन्त्रस्य अगस्त्यो भगवान् ऋषिः अनुष्टुप् छन्दः आदित्यो देवता श्रीं णिं शक्तिः शुङ्कीलकं मम आदित्यप्रसादसिद्ध्यर्थे जपे विनियोगः। ध्यानं जपाकुसुमसङ्कासं द्विभुजं पद्महस्तकं सिन्दूराम्बरमाल्यं च रक्तगन्धानुलेपनं माणिक्यरत्नखचितसर्वाभरणभूषितं सप्तास्वरथवाहं तु मेरुं चैव प्रदक्षिणम् देवासुरवरैर्वन्द्यं घृणीभिः परिसेवितं ध्यायेत् पठेत् सगुणार्भं सूर्यस्य कवचमुदा घृणिः पातु शिरोदेशे सूर्यः पातु ललाटकम् आदित्यो लोचने पातु श्रुति पातु दिवाकरः घ्राणं पातु सदा भानुः मुखं पातु सदा रविः जीवं पातु जगन्नेत्रः कण्ठं पातु विभावशुः स्कन्धो ग्रहपतिः पातु भुजौ पातु प्रभाकरः करावजकरः पातु हृदयं पातु नभो मणिः द्वादशात्माकटिं पातु सविता पातु शक्तिनी उरु पातु सूरसृष्टो जानुनी पातु भास्करः जङ्घे मे पातु मार्ताण्डो गुल्फे पातु द्विषाङ्पतिः पादौ दिनमणिः पातु पातु मित्रोऽखिलं वपुः आदित्यकवचं पुण्यं वेद्यं वज्रसन्निभं सर्वरोगभयादिभ्यो म्युच्यते नात्र संशयः संवत्सरमुपासित्वा साम्राज्यपदवीं लभेत् अशेषरोगशान्त्यर्थं ध्यायेदादित्यमण्डलम् अनेकरत्नसंयुक्तं स्वर्णमाणिक्यभूषणं कल्पवृक्षसमाकीर्णं कदम्बकुसुमप्रियं सिन्दूरवर्णाय सुमण्डलाय सुवर्णरत्नाभरणाय तुभ्यं पद्मादिनेत्रे च सुपङ्कजाय ब्रह्मेन्द्रनारायणशङ्कराय शरक्तचूर्णं ससुवर्णतोयं सा कुङ्कुमाभं सकुशं सपुष्पं प्रदत्तमादाय च हेमपात्रे प्रशस्तनादं भगवन् प्रसीद।